वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां निपातार्थप्रकरणे इवार्थविचारे द्वितीयम् अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः उपमानता द्योतकाः इवादयः न तु चन्द्रादिसदृशार्धकत्वे तात्पर्यग्राहकाः इत्यंशस्य विवरणम्। द्वितीयः अंशः उभयत्र इवदर्शनात् उपमानोपमेययोः भेदः अभेदो वा इति विचारः। तृतीयः अंशः अभेदे उपमानानि सामान्यवचनैः इति सूत्रस्य वैयर्ध्यं किल। सर्वथा यदि भेदः तर्हि उपमानोपमेयभावः न युज्यते इति विचारः। चतुर्थः अंशः किञ्चित् सामान्यं कश्चित् विशेषः यत्र तत्र उपमानोपमेये भवतः इति प्रतिपादनं। तदुत्तरं मानम् उपमानम् अनयोः शब्दयोः विशेषप्रदर्शनं। ततः चन्द्र इव मुखम् इत्यादौ आलङ्कारिकमतानुसारेण अथवा नैयायिकमतानुसारेण कथं बोधः इति विचारः। अन्तिमः अंशः पूर्वपदस्य सदृशलाक्षणिकत्वम् इति यदुक्तं तत्तु न युक्तम् इति प्रतिपादनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः चन्द्र इव मुखम् इव शब्दः वर्तते। चन्द्रादौ उपमानत्वं द्योतयन्ति एते इवादयः। साधारणधर्मवद् उपमेयप्रतीति सापेक्षत्वं कस्य वर्तते? उपमानस्य वर्तते इति प्रतिपादनम्। उपमानोपमेययोः भेदः वा अभेदो वा इत्यंशः। सर्वथा भेदः इति एकः पक्षः, सर्वथा अभेदः इति अन्यः पक्षः। पक्षद्वयं दोषग्रस्तम् अतः न युज्यते। साधारणधर्मेण अभेदः तत्तद्रूपेण भेदः इति प्रतिपादनम्। मान उपमान मानम् उपमानम् अनयोः किं वैलक्षण्यम् इति प्रतिपादनम्। उभयत्र साधारणधर्मबोधे इवादीनां तात्पर्यग्राहकत्वम्। उभयत्र नाम उपमाने उपमेये च। आलङ्कारिकमते चन्द्र इव मुखम् इत्यादौ कथं बोधः जायते इति विचारः। सादृश्यप्रतीतिः कथम्? इवादीनां द्योतकत्वमित्युक्तं तर्हि सादृश्यप्रतीतिः कथम् इति विवरणम्। पूर्वपदस्य सदृशलाक्षणिकत्वं यदुक्तं नैयायिकैः अथवा आलङ्कारिकैः तत्तु युज्यते वा न वा इति प्रतिपादनम्। चन्द्र इव मुखम् यथा चन्द्रः तथा मुखम् इत्यादौ इवादीनां द्योतकत्वमेव इति सिद्धान्तितम्। उदाहरणं चन्द्र इव मुखम् इव इत्यनेन किं द्योत्यते इत्युक्तौ स्वसमभिव्याहृते उपमानत्वं द्योतयन्ति इवादयः। इव वा यथा इत्यादयः। केचन किं वदन्ति? चन्द्र इव मुखं चन्द्रपदस्य चन्द्रसदृशे लक्षण तत्र तात्पर्यग्राहकाः इवादयः इति केचन अभिप्रयन्ति। तत्तु न युक्तम् इति पूर्वं प्रतिपादितं वर्तते। साधारणधर्मवदुपमेयप्रतीतिः उपमानत्वप्रतीतौ हेतुः।
यदि मुखं नाम साधारणधर्मवत् इदं मुखम् उपमेयम् इति यावत्पर्यन्तम् उपमेयप्रतीतिः न भवति तावत्पर्यन्तं चन्द्रस्य उपमानत्वप्रतीतिः न भवति। मुखचन्द्रादौ मुखं वर्तते, चन्द्रः वर्तते, उभयत्र साधारणधर्मान्वये अर्थात् उपमानेन उपमेयेन साकम् आह्लादकत्वादि साधारणधर्माणाम् अन्वयः भवति इति एवम् अर्थकथने एव एतादृश अर्थलाभे तात्पर्यग्राहकाः इवादयः। साधारणधर्मवदुपमेयप्रतीति सापेक्षत्वं कस्य वर्तते? उपमानस्य। तदानीमेव तस्य चन्द्रादेः उपमानत्वं घटते। साधारणधर्मवत्वेन ईषत् इतरपरिच्छेदकत्वम् उपमानत्वम् इतरपरिच्छेदकत्वम् उपमीयते अनेन। अतः साधारणधर्मवत्वेन इतरपरिच्छेदकत्वम् उपमानत्वम् ईषत् सर्वप्रकारैः न भवति। एवं परिच्छेद्यं यद्भवति नाम परिच्छेद्यत्वम् उपमेयत्वम्। एतत् सर्वं कुत्र स्पष्टीकृतम्? उपमानानि सामान्यवचनैः इति सूत्रे भाष्ये भाष्यकृता स्पष्टीकृतं वर्तते। उपमानम् उपमेयम्। तत्र उपमानम् उपपूर्वक माङ् धातुः, माङ् माने उपमीयते, मीयते अनेन इति मानम् उपमानम् उपमानम्। करणे ल्युट् प्रत्ययः, करणाधिकरणयोश्च करणे ल्युट् प्रत्ययः। तस्य को वार्थः? साधारणधर्महेतुक परिच्छेदकरणत्वम् उपमानत्वम् इति। उपमानं किम् अपेक्षते? उपमेयम् अपेक्षते। एवञ्च उपमेयसाकाङ्क्षम् उपमानं भवति। अत्र शङ्का जायते, उपमानोपमेयपदार्थयोः अभेदः स्वीक्रियते वा भेदो वा? कुतः? अभेदोऽपि दृश्यते लोके, भेदोऽपि दृश्यते, अतः भेदः अभेदो वा इति विचारः कृतः उपमानानि सामान्यवचनैः इति सूत्रे भाष्ये। उपमानं किमुक्तं? करणार्धे ल्युट् प्रत्ययः। उपमीयते, मीयते अनेन मानम्। उपमीयते इति उपमेयम्। उपमानम् इत्यत्र करणत्वम् अर्थः। उपमेयम् इत्यत्र कर्मणि प्रत्ययः। उपमेयम् उपमानम्, एकत्र करणत्वम् अन्यत्र कर्मत्वम्। एवं रीत्या उपमानोपमेययोः अर्थभेदः अस्ति। तथापि अभेदः दृश्यते। गौरिव गौः इति अभेदः दृश्यते। कुतः तत्र अभेदः उच्यते? अभेदस्य फलं किं? द्वितीयसदृशव्यवच्छेदः। नाम द्वितीयम् एतत् सदृशं पदार्थान्तरं नास्ति इति प्रतिपादनमेव अभेदस्य फलम्। अत्र प्रश्नः भवति, उपमानोपमेययोः भेदः प्रकृते ग्राह्यो वा अभेदो वा इति। तदेव भाष्ये उक्तं, किं यदेव उपमानं तदेव उपमेयं, यदेव उपमानं तदेव अनेन अभेदः सूचितः। तदनन्तरं किमस्ति? आहोस्वित् अन्यदेव उपमानम् अन्यदुपमेयम् अन्यत् अनेन भेदः सूचितः। तत्र सर्वदा अभेदः तर्हि तत्र भूयो धर्म परिच्छेद्यत्वरूप उपमेयत्वं
न संभवति, भेदेपि न संभवति, अभेदेपि न संभवति, भेदेपि न संभवति। किं न संभवति? उपमानम् उपमेयं भूयो धर्म परिच्छेद्यत्वम् उपमेयत्वम्। यदि अभेदः तर्हि भूयो धर्म परिच्छेद्यत्व रूप धर्मः मुखादेः कथं संघटते इति प्रश्नः जातः। यदेव उपमानं तदेव उपमेयं तर्हि गौरिव गौः उपमेयार्थः कः इति भाष्ये प्रश्नः कृतः। नाम यदि उपमानोपमेययोः अभेदः तर्हि उपमेयार्थः कः इति प्रश्नः। यदि अन्यदेव नाम उपमानोपमेययोः भेदः गौरिव अश्वः तर्हि उपमार्थः कः इति प्रश्नः कृतः। प्रश्नकर्तुः को वा अभिप्रायः? अभेदं स्वीकुर्मः, गौरिव गौः। अत्र उपमानोपमेयभावः इत्युच्यते। तर्हि एकस्यैव उपमानोपमेयभावबोधक इव शब्दप्रयोगः क्रियते। गौः गौः तयोः उपमानोपमेयभावबोधक इव शब्दप्रयोगः क्रियते। तस्य किं फलम् एकस्य उपमानोपमेयभावे? कुतः? कर्मकरणत्वरूप उपमानोपमेयत्वबोधः एकत्र न सम्भवति। उपमानम् इत्युक्तौ करणत्वबोधः, उपमेयं कर्मत्वबोधः एकत्र न सम्भवति किल इति प्रश्नकर्तुः आशयः। यदि सर्वदा भवदुक्तरीत्या अभेदः तर्हि उपमानत्वं नैव प्रतीयेत। इदम् उपमानम् इदम् उपमेयं कथं प्रतीयते? अतः उपमानस्य उदाहरणमेव न सम्भवति। तर्हि उपमानानि सामान्यवचनैः इति सूत्रं व्यर्थं स्यात्। कस्मिन् पक्षे? अभेदपक्षे। यदि अत्यन्तं भेदः कुत्र? गौरिव अश्वः। अत्यन्तं भेदेपि उपमानोपमेयभावः सुतरां न युज्यते, भेदेपि न युज्यते, अभेदेपि न युज्यते। तदानीम् उपमानोपमेयभावबोधक इव शब्दप्रयोगस्य नाम द्योतकस्य इव शब्दप्रयोगस्य फलं किम् इति प्रष्टुः आशयः। किञ्चित् सामान्यं कश्चित् विशेषः तत्र उपमानोपमेयभावे भवतः इति समाधानमुक्तं भाष्ये। भेदः न संगच्छते, अभेदः न संगच्छते इत्याशङ्क्या तत्र समाधानं किमुक्तं? किञ्चित् सामान्यं कश्चित् विशेषः यत्र तत्र उपमानोपमेयभावः इति। यदि सर्वदा अभेदः अथवा भेदः तदानीं साधारणधर्मः नैव सम्भवति। उभाभ्यां नान्वेति न सम्बध्यते। तथा सति इवादीनां निरर्धकत्वं स्यात् इति समाहितम्। अतः किञ्चित् सामान्यं कश्चित् विशेषः यत्र तत्र उपमानोपमेयभावः। कुत्र एतादृशः घटते लभ्यते, कुत्र समन्वयः भवति इत्युक्तौ एकम् उदाहरणं। शस्त्री श्यामा देवदत्ता इति। शस्त्रीव श्यामा, शस्त्री श्यामा। अत्र शस्त्री तद्गतधर्मः शस्त्रीत्वं, श्यामात्वम् एवं देवदत्तात्वम्। अर्थात् शस्त्रीत्वेन देवदत्तात्वादिना तत्र भेदः वर्तते। किञ्चित् सामान्यं
कश्चित् विशेषः अत्र भेदः शस्त्रीत्वेन देवदत्तात्वेन भेदः तर्हि अभेदः कथम् इत्युक्तौ विशेषः श्यामत्वादि साधारण धर्मः वर्तते श्यामगुणः पूर्वत्र परत्र संबध्यते तेन अभेदः अत्र प्रश्नः भवति श्यामगुणः भिन्नभिन्नः भवति कथं तेन अभेदः इत्युक्तौ गुणस्य भेदेपि श्यामत्वेन ऐक्यं वर्तते अतः साधारणधर्मत्वं घन इव श्यामः देवदत्तः एवञ्च घनत्वेन देवदत्तत्वेन भेदः श्यामत्वेन अभेदः एवं रीत्या उपमानोपमेय भावः घटते उपमानम् इति पदं प्रयुक्तं तस्य को वा अर्थः कस्मात् उपमानशब्दस्य निष्पत्तिः मानं मीयते अनेनेति मानम् उपमानम् इति समासः कर्तव्यः मानम् उपमानम् अनयोः शब्दयोः वैलक्षण्यं किम् इति विचारयामः मानम् उप इति नास्ति मानम् उपसर्गयोगः नास्ति तस्य को वा अर्थः मानं नाम मीयते अनेन पात्रविशेषः अनिर्ज्ञातार्थ ज्ञानार्थम् उपादीयते अर्थात् अनिर्ज्ञातमर्थं ज्ञास्यामि व्रीहिः वर्तते कियत् परिमाणकः इति न ज्ञातम् अतः तत्र प्रस्थविशेषः पात्रविशेषः स्वीकृतः अनिर्ज्ञातमर्थं ज्ञास्यामि इति अयं मानशब्दस्य अर्थः उपमानम् इदानीं समासः कर्तव्यः उप भाष्यम् उप तत्समीपे यन्नाच्यन्ताय मिमीते तत् उपमानम् उप यन्नाच्यन्ताय मिमीते तत् उपमानम् गौरिव गवयः इति भाष्यम् अत्र को वा अभिप्रायः मानं मानं नाम प्रस्थादि पात्रविशेषाः अनिर्ज्ञातस्य अर्थस्य साकल्येन अनेन ज्ञायते अर्थस्य ज्ञानं भवति यथा मानं प्रस्थादि विशेषः साकल्येन ज्ञापकः भवति मानं ज्ञापकं भवति तथा साकल्येन ज्ञापकम् उपमानं न भवति कुत्र प्रस्थादिना एतादृशपरिमाणकः अयम् एतावत् परिमाणकः इति निष्कृष्टतया ज्ञातुं शक्यते गौरिव गवयः गौः ज्ञातः परिपूर्णतया ज्ञातः परन्तु गवयः कथं वर्तते इति न ज्ञातः अनिर्ज्ञातः तदानीं गौः कतिपयधर्मैरेव तद्गतैः कं ज्ञापयति गवयं ज्ञापयति गवि यावन्तः धर्माः वर्तन्ते तावन्तः सर्वेपि गवयमृगे न सन्ति यदि वर्तन्ते चेत् तर्हि कथं तत्र न सन्ति कतिचन धर्माः तदानीं तद्दृष्ट्वा तादृशधर्मैः अयं गवयपदवाच्यः इति तस्य उपमितिः जायते सर्वैः धर्मैः ज्ञापयति वा उपमानं न कतिपयधर्मैरेव गवयं ज्ञापयति उपमानं मानं तावत् सर्वैः धर्मैः साकल्येन ज्ञापयति अयं मानशब्दस्य उपमानशब्दस्य च भेदः तत्समीपे नाच्यन्ताय मिमीते तत् उपमानम् इति भाष्यम् उप तत्समीपे नाच्यन्ताय मिमीते तत् उपमानम् अच्यन्ताय न मिमीते सर्वैः धर्मैः न कतिपयधर्मैः इति प्रस्थादि यत्
మానం వర్తతే ఆత్యంతిక అభేదేన అథవా భేదేన వా బ్రీహ్యాదీన్ పరిచ్ఛన్నతి. అర్థాత్ ప్రయోగే భేదః. కథం ఇత్యుక్తౌ వృద్ధిరాదేయిచ్ ఆదేయిచాం వృద్ధిః భేదः अस्ति वा न वा? अस्ति. वृद्धिरादेयिच् समान विभक्तिकत्वम्. आदेयिचां वृद्धिः वृद्धिसंज्ञा. तदानीं विभक्तिभेदः. एवमेव अत्र पश्यामः. परिच्छेदकः कः? परस्थः. परिच्छेद्यः व्रीहिः. प्रस्थः व्रीहिः वृद्धिः आदेयिच्. तदानीं परिच्छेद्ये परिच्छेदकत्वस्य आरोपात् अत्र आत्यन्तिक अभेदः. प्रस्थः परिमाणम् अस्य इत्युक्तौ भेदः. चन्द्र इव मुखं प्रकृते चन्द्रत्वादिना भेदः. आह्लादकत्वादि साधारणधर्मेण विशेषरूपेण अभेदः. सामान्येन सामान्यधर्मः तेन अभेदः. एवञ्च भेदः वर्तते अभेदोऽपि वर्तते उपमानोपमेयभावी. उपमानानि सामान्यवचनैः तर्हि मान शब्दः अन्यः. उप इत्यनेन समासः कार्यः. कैयटेन किमुक्तं? यदि अव्ययीभाव समासः उपकृष्णं तद्वत् नपुंसकत्वम् अव्ययत्वं सर्वम् आगच्छति. उपमानम् इत्येव भाव्यम्. उपमानानि बहुवचनान्तप्रयोगः नैव सङ्गच्छेत. अतः निपातनात् तत्पुरुषः इति कैयटेन व्याख्यातम्. मञ्जूषाकृता कथं व्याख्यातम् इत्युक्तौ हीनार्थक उपशब्देन कर्मधारयः उपमानानि उपमानानि इति. उपहीनम् उपशब्दस्य हीनार्थकत्वम् अस्ति वा इत्युक्तौ अस्ति. भाष्यं प्रमाणत्वेन प्रदर्श्यते. उपोधिके च उपहरिं सुराः. तत्र आधिक्यं कदाचित् हीनार्थकत्वम्. उप इत्यस्य हीनार्थकत्वम् अस्ति. एवमेव सुराः हीनाः हीनार्थकत्वम् अत्र उप इत्यनेन द्योच्यते. अधिके च इति पदात् हीनरूपः अर्थः अपि गृह्यते. एवञ्च तत्समीपे इति किल भाष्यं. समीपे इति पदं हीने इत्यस्य उपलक्षणम् इति मञ्जूषाकारः. तस्य नाम मानस्य समीपे हीने नात्यन्तायमिमीते तत् उपमानम्. उभयत्रापि साधारणधर्मसम्बन्धः. तत्र इवादीनां तात्पर्यग्राहकत्वम् उपमानता द्योतकत्वम् एवं उभयत्र साधारणधर्मसम्बन्धे तात्पर्यग्राहकत्वञ्च इवादीनां. चन्द्र इव मुखम् अत्र स्वसमभिव्याहृते उपमानतां द्योतयति इवादिः. साधारणधर्मवदुपमेय प्रतीतिं विना उपमानता प्रतीतिः उपपद्यते वा नोपपद्यते. अतः उपमाने उपमेये उभयत्र साधारणधर्मसम्बन्धे इवादीनां तात्पर्यग्राहकत्वञ्च. एवञ्च बोधः कथं जायते इत्युक्तम्. आह्लादकोपमानभूत चन्द्राभिन्नम् आह्लादकं मुखम्. आह्लादकोपमानभूत चन्द्र अभिन्नम् आह्लादकं मुखम्. आह्लादकत्वम् उभयत्र अन्वेति चन्द्राभिन्नं मुखम् इति. आह्लादयति चन्द्र इव मुखम्
ఆహ్లాదయతి తిङन्तस्थलं स्वीकुर्मः। तत्र कथं बोधः इत्युक्तौ तिङन्तस्थले साधारणधर्मसम्बन्धः विशेष्यतया अयं विशेषः। साधारणधर्मसम्बन्धः विशेष्यतया नाम साधारणधर्मविशेष्यक बोधः जायते। कथं जायते आह्लादयति इत्यत्र उपमान चन्द्रकर्तृक आह्लादाभिन्नः मुखकर्तृकः आह्लादः इति बोधः। अन्यत्र तिङन्तस्थल भिन्नस्थले विशेषणतया साधारणधर्मस्य विशेषणत्वं न तु विशेष्यत्वम्। आलङ्कारिकाः चन्द्र इव मुखं चन्द्रपदस्य चन्द्रः अर्थः इव शब्दस्य सादृश्यं निरूपितत्वसम्बन्धेन चन्द्रपदार्थस्य अन्वयः। चन्द्रनिरूपितं यत् सादृश्यं तत्प्रयोजक मुखकर्तृकः आह्लादकः। तत्प्रयोजकः मुखकर्तृकः आह्लादकः इति एवं रीत्या शब्दबोधम् अन्वयन्ति। अर्थात् चन्द्रपदार्थस्य निरूपितत्वसम्बन्धेन सादृश्ये अन्वयः, सादृश्यस्य प्रयोजकत्वसम्बन्धेन आह्लादे अन्वयः। एवं चेत् उपमानोपमेययोः समानवचनकत्वं दुर्लभम्, अयं दोषः। एवं न उपमानोपमेययोः समानविभक्तिवचनकत्वम् इति नियमः वर्तते किल इत्युक्तौ तथा नियमः व्याकरणशास्त्रे कुत्रापि नास्ति। इदानीम् आक्षिपति ग्रन्थक मञ्जूषाकारमते समानधर्मवत्वेन तयोः अभेदबोधः। तथापि चन्द्रः अन्यः मुखम् अन्यत् स्वरूपतः भेदः वर्तते, समानविभक्तिकत्वं कथम् इति प्रश्नः। तस्य समाधानमुच्यते सत्यं स्वरूपतः भेदः वर्तते, परन्तु साधारणधर्मवत् उपमानं साधारणधर्मवत् उपमेयं साधारणधर्मवत्वेन तत्र अभेदोपचारः। अत एव प्राचीनाः किं वदन्ति भेदाभेदप्रधाना उपमा इति। औपचारिकः अभेदः वास्तविकः भेदः सर्वदा अभेदे उपमानोपमेय भावे उपमानगत भूयो धर्म परिच्छेद्यत्वरूप उपमेयत्वं न संभवति। सर्वदा यदि भेदः तदानीमपि उपमानोपमेय भावः न संभवति। गौः अश्वः भेदः वर्तते, अतः साधारणधर्मरूपेण अभेदः। घनत्वेन अथवा चन्द्रत्वेन मुखत्वेन तत्तद्रूपेण भेदः। आलङ्कारिकोक्त बोधः पूर्वम् उक्तं चन्द्रनिरूपितं यत् सादृश्यकं तद्बोधः स च बोधः निराकृतः। अरविन्दमिव सुन्दरं वदनम्। अत्र आलङ्कारिकाः कथं बोधं वर्णयन्ति? अरविन्दनिरूपित सादृश्यप्रयोजक सौन्दर्यवदभिन्नं मुखम्। अरविन्दनिरूपितं यत् सादृश्यं तत्प्रयोजकं यत् सौन्दर्यं तद्वदभिन्नं मुखम् इति। चन्द्रनिरूपित सादृश्यप्रयोजक आह्लादवदभिन्नं मुखम् इति एवं रीत्या बोधं वर्णयन्ति। परन्तु अयं न युक्तः। कथं बोधः वक्तव्यः? समानवचनकत्वं नोपपद्यते इति दोषः पूर्वमुक्तः। अतः कथं बोधः वक्तव्यः? अरविन्दमिव सुन्दरं वदनं सुन्दरोपमानभूत अरविन्दाभिन्नं सुन्दरं वदनम् इति एवं रीत्या बोधः वक्तव्यः। वनं गज इव शूरः समरभूमिं गच्छति। वनं गज इव शूरः समरभूमिं गच्छति। अत्र बोधः कथम् इत्युक्तौ उपमान गजकर्तृक वनगमन अभिन्नं शूरकर्तृक समरभूमि गमनम् इति
వైయాకరణమతానుసారేణ శబ్దబోధः. సమరభూమిం గచ్చతి, అత్ర సాధారణధర్మः గమనం, గచ్చతి తస్యైవ విధేయత్వం. అతః సాధారణధర్మవిధేయక జ్ఞానం జాయతే. వ్యాఘ్ర ఇవ శూరః పురుషः సః గచ్చతి. అత్ర శౌర్యం సాధారణధర్మः, శూరः పురుషः. అత్ర సాధారణధర్మస్య విధేయత్వం నాస్తి గమనస్య, సాధారణధర్మస్య ఉద్దేశ్యత్వం. అతః సాధారణధర్మోద్దేశ్యక జ్ఞానం జాయతే. సాధారణధర్మోద్దేశ్యకం జ్ఞానం తత్ర అథాత్ బోధः జాయతే. కథం జాయతే? ఉపమాన వ్యాఘ్రాభిన్న శూరపురుషకర్తృకం గమనం ఇతి. ఉపమాన వ్యాఘ్రాభిన్న అర్థాత్ శూరపురుషకర్తృకం గమనం ఇతి. వ్యాఘ్ర ఇవ యః శూరః నామ శౌర్యగుణవిశిష్ట, శౌర్యరూప సాధారణధర్మः వ్యాఘ్రేణాపి అన్వేతి. అత్ర శంకా జాయతే. ఉపమానోపమేయయోః సాధారణధర్మవత్వే తాత్పర్యగ్రాహకత్వం కేషాముక్తం ఇవాదీనాం ఇత్యుక్తం కిల. తర్హి తదనీం సాధారణధర్మవత్వేన అభేదः ప్రతీయతే. భవతు తర్హి సాదృశ్యప్రతీతిः కథం? ఇవార్థः సాదృశ్యం इति वक्तुं नैव शक्यते. तस्य समाधानमुच्यते. चंद्र इव मुखम् उपमानोपमेययोः सादृश्यप्रतीतिः आर्थी भवति, अर्थतः लभ्यते. इव इत्यस्य सादृश्यम् अर्थः इति न युज्यते, नोचितं. पूर्वं प्रतिपादितम् एतत् सर्वम्. एवञ्च इवादीनां द्योतकत्वं तात्पर्यग्राहकत्वं सादृश्यं तावत् अर्थतः लभ्यते. ममटाचार्यैः प्रतिपादितं वर्तते. उपमा द्विविधा, श्रौति आर्थी. इवादि शब्दप्रयोगे एवं इवार्थक तत्र तस्यैव चन्द्रवत्, चन्द्रस्य इव चन्द्रवत्. तत्र सादृश्यप्रतीतिः श्रौति. चंद्रतुल्यं नाम सदृशम् इत्यादौ आर्धी. तत्र तेन तुल्यं क्रिया चेद्वतिः, तुल्यार्थे तत्र वति प्रत्ययः. आर्धी श्रौति. उपमा प्रथमस्थले इवादि शब्द प्रयोगे उपमा श्रौति, तुल्यादि शब्द प्रयोगे उपमा आर्थी. उभयत्र साधारण धर्म संबंधः इति. इवार्थः सादृश्यम् इति न, उपमा श्रौति उपमानोपमेय भावः श्रुत्या लभ्यते इवादि प्रयोगे. तत्र तात्पर्यग्राहकाः इवादयः. एवञ्च एतावत्पर्यन्तं किं सिद्धान्तितम्? इवादीनां स्वसमभिव्याहृते उपमानता द्योतकत्वम् इति. तदेव युक्तम्. शस्त्री श्यामा, शस्त्रीव श्यामा. उपमानं किं? शस्त्री. श्यामा शब्देन समासः कार्यः. कथं कार्यः? केन सूत्रेण कार्यः इति विचारः. उपमानानि सामान्यवचनैः इति सूत्रेण समासः वक्तव्यः. तस्य कोवार्थः? उपमानवाचक शब्दाः सामान्यवचनैः साधारणधर्मविशिष्ट उपमेय वचनैः उपमेयवाचकैः शब्दैः समानाधिकरणे इत्यधिकारे वर्तते. समानाधिकरणैः समस्यते इत्यर्थः. इदानीं शस्त्री श्यामा घनश्यामः
तत्र घनश्यामः उदाहरणं स्वीकुर्मः अथवा शस्त्रीश्याम पूर्वपदस्य तत्सदृशलाक्षणिकत्वे घनपदस्य घनसदृशः इत्यर्थः घनश्यामः घनसदृशः श्यामः समासे परन्तु विग्रहे तत्सदृशे अलौकिक विग्रहे च तत्सदृशे लक्षणा वक्तव्या तत्र पूर्वपदस्य तत्सदृशलाक्षणिकत्वे समासे घनसदृशः अलौकिक विग्रहे च तत्सदृशे लक्षणा सदृशे यदि लक्षणा तर्हि उपमेयपरत्वेन शस्त्री उपमेयपरत्वं घनः उपमेयपरत्वं उपमानवाचकत्वं नास्ति तर्हि उपमानानि सामान्यवचनैः समासः न भवेत् भवतु भूतपूर्वगतिम् आश्रित्य उपमानत्वं स्वीक्रियते समासः कुतो न भवति इत्युक्तौ तथा वक्तुं न शक्यते कुतः चन्द्रः उपमानत्वमस्ति वा केवलं मुखं केवलं चन्द्रः उपमानत्वम् उपमेयत्वं नास्ति अतः भूतपूर्वगतिः इति वक्तुं न शक्यते घन इव श्यामः अलौकिक विग्रहः कथं वर्तते तस्य घनासु श्यामासु घनासु श्यामासु तत्र भूतपूर्वगत्या घनशब्दस्य उपमानत्वं नास्ति यदि उपमानत्वं नास्ति तर्हि समासेपि भूतपूर्वगतिः इति न्यायेन निर्वाहः न भवति अतः सदृशे लक्षणा चेत् समास एव न भवति सदृशलाक्षणिकत्वे उपमानानि सामान्यवचनैः इति समासस्य प्रवृत्तिः न भवेत् पुनः शङ्कते भवतु पूर्वपदस्य सदृशे लक्षणा तस्य उपमेयपरत्वं तथापि घनेन तुल्यः घनशब्दः उपमानबोधकः घनेन इत्युक्तम् इत्युक्तौ तदपि न युक्तं कुतः घनेन तुल्यः इति विग्रहं यथा कथञ्चित् स्वीकृत्य तद्गत उपमानत्वम् आश्रित्य प्रकृते भूतपूर्वगत्या निर्वाहः इति वक्तुं न शक्यते कुतः घनश्यामः इत्यस्य घनेन श्यामः घनेन तुल्यः इति विग्रहः न घनश्याम इत्यस्य घनेन तुल्यः इति विग्रहवाक्यं भवितुं नार्हति मास्तु विग्रहत्वं तद्गतम् उपमानत्वं स्वीक्रियतां को वा दोषः इत्युक्तौ तथा तद्गत उपमानत्वं यत्र कुत्रापि उपमानत्वं स्वीकृत्य अत्र निर्वाहः इति वक्तुं न शक्यते वृत्तौ तद्विग्रहे च उपमानवाचकस्यैव ग्रहणम् उचितम् घनेन तुल्यः एतत् विग्रहवाक्यं न भवति भवतु कथञ्चित् स्वीकुर्मः इत्युक्तौ अन्यत्र दोषः भवति कुत्र घनतुल्य घनश्यामः तत्र दोषः नास्ति भवतु सदृशलक्षणायाम् अन्यत्र दोषः मृगचपला अत्र पुंवद्भावः न भवेत् मृगीव चपला मृगी मृगी शब्दस्य तत्सदृशे लक्षण पुंवत्कर्मधारय जातीय देशीयेषु मृगी सु चपलासु समासे मृगी इत्यस्य तत्सदृशे लक्षण एकत्र समानाधिकरण्यम् अस्ति अन्यत्र समानाधिकरण्यं नास्ति यत्र वृत्तौ विग्रहे च समानाधिकरण्यं तत्रैव सूत्रं प्रवर्तते यथा महाराज्ञी महती च सा राज्ञी च तत्र समानाधिकरण्यमस्ति प्रकृते समानाधिकरण्यं नास्ति तत्र पुंवद्भावः न भवेत् अयं दोषः लौकिक विग्रहे वैयधिकरण्यं समासे
పూర్వపదస్య సదృశలాక్షణికత్వే తత్ర సమానాధికరణ్యం, ఉభయత్ర సమానాధికరణ్యం నాస్తి. అతః అతయేవ దర్శనీయాయాః మాతా తత్ర సమానాధికరణ్యం. దర్శనీయ మాతా తత్ర భవతు నామ దర్శనీయాయాః మాతా సమానాధికరణ్యం నాస్తి. అతః పుంవద్భావः న. మంజూషాయాం అయం విచారः కృతः. వృత్తౌ విగ్రహే చ ఏకవిశేష్యక ప్రతీది జనకత్వేన సమానాధికరణ్యం అస్తి, పుంవత్వం కుతో న భవతి ఇది ఆక్షేపः కృతः. తత్ర కథం సమానాధికరణ్యం, కథం తత్ర పుంవద్భావస్య ప్రవృత్తిః ఇది విచారः కృతः. స చ వివ్రియతే వృత్తౌ దర్శనీయా మాతా తత్ర ఉపసర్జనపదేన పృథక్ స్వార్థస్య ఉపస్థితిః నాస్తి వృత్తౌ. తథా చ షష్ఠీ సమాసేపి దర్శనీయ మాతా ఏకార్థ ముఖ్య విశేష్య బోధజనకత్వ రూప సమానాధికరణ్యం వర్తతే. వృత్తౌ ఉపసర్జనపదేన పృథక్ అర్థస్య ఉపస్థితిః నాస్తి, ఏకార్థ విశేష్య బోధజనకత్వ రూప సమానాధికరణ్యం వర్తతే కిల ఇది శంకా కృత. తస్య సమాధానం కిముక్తం మంజూషాయాం వృత్తి విచారే వృత్తేః పూర్వమపి యత్ర సమానాధికరణ్యం నామ విగ్రహే తత్రైవ పుంవత్వం భాష్య సమ్మతం ఇత్యుక్తం తత్ర గ్రంథే. యువతి జాయా యస్య సహ యువజాని వాక్యేపి సమానాధికరణ్యం వృత్తావపి సమానాధికరణ్యం అత ఏవ పుంవద్భావః. దర్శనీయాయాః మాతా తత్ర పదద్వయం వర్తతే, భిన్న భిన్నార్థ విశేష్యక బోధజనకత్వం తత్ర వర్తతే. అతః సమానాధికరణ్యం నాస్తి, పుంవత్వ ప్రసక్తిః తత్ర నాస్తి. ఉపమానానీతి సూత్రభాష్య వ్యాఖ్యానే కయ్యటేన కిముక్తం పూర్వావస్థాశ్రయణే చ శస్త్ర్యాః ఉపమానవాచిత్వం నామ భూతపూర్వగతిః. తన్మతం మంజూషాకృత నిరాకృతం. కుతః మృగీవ చపల మృగచపల తత్ర పుంవద్భావः న భవేత్. సమాసే అలౌకిక విగ్రహే చ పూర్వపదస్య సదృశపరత్వం సదృశలాక్షణికత్వం తదపి నయుక్తం. దోషద్వయం తత్ర మృగచపల పుంవద్భావ అనాపత్తిః దోషः. ఏవంచ సర్వదా ఇవాదీనాం ఉపమానతా ద్యోతకత్వం ఏవమేవ తాత్పర్య గ్రాహకత్వం ఉభయత్ర సాధారణ ధర్మ సంబంధః వర్తతే ఇత్యత్ర తాత్పర్య గ్రాహకత్వం. అయం సిద్ధాంతః.